स्वर्गान्निराकृताः सर्वे तेन भुवि विचरन्ति यथामर्त्या महिषेण दुरात्मना एतद्वः कथितम् सर्वममरारिविचेष्टितम् शरणम् च प्रपन्ना वधस्तस्य विचिन्त्यताम् इत्थन्निशम्य देवानाम् वचांसि मधुसूदनः चकारकोपम् शम्भुश्च भृकुटीकुटिलाननौ ततोऽतिकोपूर्णस्य चक्रिणोऽवदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषाम् चैव देवानाम् शक्रादीनाम् शरीरतः निर्गतम् सुमहत्तेजस्तच्चैक्यम् समगच्छत अतीव तेजसः कूटम् ज्वलन्तमिव पर्वतम् ददृशुस्तेऽसुरास्तत्र ज्वालाव्याप्त्यधिगन्तरम् अतुलम् तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थन्तदभोन्नारी व्याप्तलोकत्रयन्तुषा यदभोच्छाम् भवन्तेजस्तेनाजायत तन्मुखम् याम्येन चाभवन् केशा बाहवो विष्णुतेजसा